प्रकृतिं पुरुषञ्चैव उभावपि विकारांश्च गुणांश्चैव विद्धिप्रकृतिसम्भवान् प्रकृतिं पुरुषञ्चैव प्रकृतिम् आघत इल यलो पुरुषञ्चैव ವಿದ್ಯನಾದಿ ನಾದಿ ಎರಡು ದೀರ್ಘ ವಿದ್ಯನಾಿ ಉಭಾವಪಿ ಕೊನೆಗೆ ಪಿ ರಸ್ವ ಇದೆ ಇಲ್ಲಿ ಉಭಾವಪಿ ಅಂತ ಪೀನ ದೀರ್ಘ ಹೇಳ್ಬಾರ್ದು ಪಿರಸ್ವ ರಸ್ವ ಬರಬೇಕು ಉಭಾವಪಿ ವಿಕಾರಾಂಶ್ಚ ಗುಣಾಂಶ್ಚೈವ ವಿಕಾರಾಂಶ್ಚ ಗುಣಾಂಶ್ಚೈವ ಎರಡು ಶಬ್ದಗಳಲ್ಲಿ ಅನುಸ್ವಾರದ ಉಚ್ಚಾರಣೆ ಆ ರೀತಿ ವಿಕಾರಾಂಶ್ಚ ಗುಣಾಂಶ್ಚೈವ ಈ ರೀತಿ ಬರಬೇಕು ವಿದ್ಧಿಪ್ ಪ್ರಕೃತಿ ಸಂಭವಾನ್ ವಿದ್ಧಿಪ್ ವಿದ್ಧಿ ಎರಡು ಅಕ್ಷರರ ಸ್ವ ಎರಡು ಅಕ್ಷರಗಳ ಮೇಲೆ ಆಘಾತ ವಿದ್ಧಿಪ್ प्रकृति संभवान समेले आधा ता विद्धि प्रकृति संभवान नो पूर्ति श्लोक मत तो में प्रकृतिम पुरुषांचायि उभावपि विकारांश्च उष्टगुणाः उष्टायि विद्धि प्रकृति संभवान ಕಾರ್ಯಕರಣ ಪ್ರಕೃತಿ ಪ್ರಕೃತಿರುಚ್ಯತೆ ಪುರುಷ ಸುಖದ ಭೋಕ್ತೃತ್ವೇ ಹೇತು ರುಚ್ಯತೆ ಕಾರ್ಯಕರಣ ಕರ್ತೃತ್ವೇ ಮೊದಲನೇ ಚರಣದಲ್ಲಿ ಒಂದೇ ಒಂದು ಆಘಾತ ಅದು ಕರ್ತೃತ್ವನಲ್ಲಿ ಥರುಮೆಲೆ कार्यकण कर्तृत्व कर कार्यकर्ण कर्तत्व कर प्रकृति ऋच्यते हे प्रकृति, प्रकृति प्रकृति। प्रकृति प्रकृति तो प्रकृति प्रकृति अंत प्रकृति प्रमे आघात कोवश्यकते हे हेतु प्रकृति ऋच्यते मेले आघात मुदे अर्धर्त सेरी संयुक्ताक्षर हे हेतु प्रकृतिरुच्यते पुरुषस् सुख दुःखानां पुरुषः सुख पुरुषस् सुख विसर्गद अर्धस मन सुख वट्टिगे सुख भोक्तृत्वे भोक्तृत्वे हेतुरुच्यते नोड़ो मूल मूलगीत प्रकार कार्यकर्णकर्तृत् हेतु प्रकृतिच्युखुखा भोक्तृ हेतु प्रकृतिस्थो हि भूंते प्रकृति जान गुणा कारण जन्मसु पुरुष पुरुष प्रकृतिस्थो ही प्रकृतिस्थोले आघत थो महाप्राण दीर्घ चरण को ही ह्रस्व प्रकृतिस्थो ही भुङ्क्ते भुङ्क्ते प्रकृति भुङ्क्ते प्रकृतिजान् गुणा कारणम् अनुस्वारद उच्चारणे एकवर्गद अनुनासिकरीति कारणं गुणसङ्गोऽस्य गुणसङ्गोऽस्य सदसद्योनि जन्मसु सदसद्यो सद्यो सद्यो स मेले आघात सदसद्यो निजन्मसु जन्मसु जन्मसु कोने सु ह्रस्व सद जन्मसु नोडोण पूर्ति श्लोक मूलगीतया प्रकार पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं सदसद्योनि जन्मसु